स्वाक्षामद्देवो अतिदुरिताय परिगे रत्नोषिकमेद्यो अध्वरे सुतनाथोदानं यच्च सत्से स्वाञ्जाग्ने धनुवं विप्रय स्वामर्भञ्च सौभगमाय दश्व भोविर्दुष्टमयुधो निषिद्धं तवेरेन्द्र विष्णोरनुसञ्जनेम नागस्य पृष्ठमपि संवदा नो वैष्णवे लोकैकमादयन्त कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ हिरण्यवर्णा हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः सा महावगजातवेदो लक्ष्मीमनवगामिनी यस्यां हिरण्यं विन्देयं गामिष्वं पुरुषानघम् अश्वपूर्वामृतमध्यामध्यनाथप्रबोधिनी श्रियं देवीमुपह्वये श्रीमादेवी कृतदां कां षोड्विधां हिरण्यप्राकारां मात्रां वदन्ते तृप्तां दर्भयन्ते पद्मेधिकां पद्मवर्णां दामिवोपह्वये श्रियं चन्द्रां प्रभासां यशचार्वदन्तीं श्रियं भोगे देवदृढामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेण जलां तां वृणे आदित्यवर्णे तपसो निजातो वनस्पतिस्तव वृक्षोऽसबिल्वः तस्य पदानि तपसां वदतुमायान्तराया च माया लक्ष्मीः उवैतु मां देवसखकीर्तिक्षमणिना सह प्रादुर्भूतोऽपि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुद्धिपादामदां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अबोधमसमेद्धं च सर्वान् निर्नुत मे गृहात् अन्धद्वारानुदादर्शां नित्यपुष्टां करीषिणीः ईश्वरीं सर्वभूतानां दामिवोपह्वये श्रियं मनसका ममाभूतिं वासः सत्यमधीमहि पशूनां रूपमन्नसमयिते श्रियदायजः कत्वमेन प्रजाभूता मयि सम्भवगर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आवश्नुदन्तु सिद्धानि दिग्वेदवस मे गृहे निजदेवीं मातरपुंस्त्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावगजातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं प्रभूतं गावो दाशोऽस्मान् विन्देयं पुरुषानघम् विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो